श्रीगुरुभ्यो नमः। शङ्खं चक्रं च चापं परशुमसिमिषुं शूलपाशाङ्कुशाग्निं बिभ्राणं वज्रकेटौ हलमुसलगदा कुन्तमत्युग्रदंश्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजनप्राणसंहारचक्रम्। श्री सुदर्शन अष्टोत्तर शतनाम स्तोत्रम्। सुदर्शनश्चक्रराजः तेजो व्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः सौदामिनी सहस्राभो मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः हरान्तःकरणोद्भूतरोषभीषणविग्रहः हरिपाणिलसत्पद्मविहारारमणोहरः श्रीकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः चतुर्दशसहस्रारः चतुर्वेदमयो नलः भक्तचान्द्रमसज्योतिः भवरोगविनाशनः रेपात्मको मकारश्वरक्षो शृग्रूषिताङ्गकः सर्वदैत्यग्रीवनाळविभेदनमहागजः भीमदंश्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः रजोगुणाकृतिशूरो रक्षकुलयमोपमः नित्यक्षेमकरः प्राज्ञः पाषण्डजनकण्डनः नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः बलिनन्दनदोर्दण्डकण्डनो विजयाकृतिः मित्रभावी सर्वमयो तमो विध्वंसकस्तथा रजः सत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत् हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक् परमात्मा परञ्ज्योतिः पञ्चकृत्यपरायणः ज्ञानशक्तिबलैश्वर्य वीर्यतेजः प्रभामयः सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः जीवो गुरुर्हंसरूपः पञ्चाशत्पीठरूपकः मातृकामण्डलाध्यक्षो मधुध्वंसी मनोमयः बुद्धिरूपाश्चित्तसाक्षी सारो हंसाक्षरद्वयः मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः ओङ्काररूपी पूर्णात्मा आम्कारः साध्यबन्धनः ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः क्लीङ्कारमोहनाकारो कुम्पट् अक्षोभणाकृतिः इन्द्रार्चितमनोवेगो धरणीभारनाशकः वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः इति श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम् समाप्तम्। श्री सुदर्शन कवचम्। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः नारद उवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टार्थसाधकं कवचस्यास्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् तथा स्मृतम् सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते ह्रां बीजं शक्तिरत्रोक्ता ह्रीं क्रों कीलकमिष्यते शिरः सुदर्शनः पातु ललाटं चक्रनायकः घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम सहस्रारश्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धाम मामकं मध्यं पातु महावीर्यः त्रिनेत्रोणाभिमण्डलं सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः
सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायो जानुनी तु जगत्पतिः जङ्गी पातु ममाजस्रम् अहिर्बुध्न्यः सुपूजितः गुल्पौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णो निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवं कूष्माण्डचण्डभूताद्याः ये च दुष्टाग्रहाः स्मृताः पलायन्ते निशम्बिताः वर्मणोऽस्य प्रभावतः कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्त्येतन्मन्त्रिताम्बुपानात् सप्तदिनावधि अनेन मन्त्रितामृत्स्नां तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत् त्रिजगन्नरः वर्णमोऽस्य प्रभावेन सर्वान् कामान् अवाप्नुयात् इति श्रीभृगुसंहितोक्तं श्रीसुदर्शनकवचं समाप्तम्। श्रीसुदर्शनषट्कम् सहस्रादित्यसङ्काशं सहस्रवदनं प्रभुं सहस्रदं सहस्रारं प्रपद्येकं सुदर्शनं सहस्रादित्यसङ्काशं सहस्रवदनं प्रभुं सहस्रदं सहस्रारं प्रपद्येकं सुदर्शनं हसन्तं हारकेयूरमुकुटाङ्गदभूषणं भूषणैर्भूषिततनुं प्रपद्येकं सुदर्शनं स्राकारसहितं मन्त्रं पठन्तं शत्रुनिग्रहं सर्वरोगप्रशमनं प्रपद्येकं सुदर्शनं रणत्किङ्किणिजालेन राक्षसघ्नं महाद्भुतं व्याप्तकेशं विरूपाक्षं प्रपद्येकं सुदर्शनं हुङ्कारभैरवं भीमं प्रणतार्तिहरं प्रभुं सर्वपापप्रशमनं प्रपद्येकं सुदर्शनं पट्कारान्तमनिर्देश्यं महामन्त्रेण संयुतं शुभं प्रसन्नवदनं प्रपद्येकं सुदर्शनं पट्कारान्तमनिर्देश्यं महामन्त्रेण संयुतं शुभं प्रसन्नवदनं प्रपद्येकं सुदर्शनम् एतैः षड्भिस्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोति सर्वात्मा सर्वत्र विजयी भवेत् एतैः षड्भिस्तुतो देवो भगवान् श्रीसुदर्शनः रक्षां करोति सर्वात्मा सर्वत्र विजयी भवेत् इति श्रीसुदर्शनषट्कं समाप्तं। श्रीगुरुभ्यो नमः। हरिः ओम्।